नमस्कार सगळ्यांना आज आमच्या बिल्डिंगमध्ये म्हणजे मध्ये गणपती बाप्पाने प्राणप्रिष्ठा करणार आहे ते आज आम्ही तुम्हाला दाखवणार आहोत ना पण खूप नमाज करणार आहे तर बघा गणपती बाप्पा आता मोठी आणत आहेत ते आम्ही तुम्हाला दाखवत नंतर दा प्राणप्रतिष्ठा दाखवणार आहोत प्राणप्रतिष्ठाच्या आधी होम झालेला आहे नवग्रह मंडल आणि वास्तू मंडल सगळं केलेलं आहे पूजा झाली आहे नवग्रह मंडळाची मंडळाची आणि होमची पण झालेली आहे आता पाठ प्रतिष्ठा होणार आहे पतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं धृतं वच्मि सत्यं वच्मि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्तात् अवोदरातात् सर्वतो मां पाणिपाणिसमन्तात् त्वं वां मयस्त्वं द्वाम चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं यो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तोजायते सर्वं जगदिदं त्वत्प्रस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणप्रयातीतः त्वम् अवस्थात्रयातीतः त्वम त्वं देहत्रयाधीतः त्वं कालत्रयातीतः त्वम धारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वम् योगिनो ध्यानन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मा भूर्भुवः गणादिम् पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धीं तारेण रुद्रम् एतत् त्वमनुस्वरूपम् पूर्वरूपम् पूर्वरूपम् <Sess> <Sess> रूपम् अनुस्वारश्चान्तयरूपं बिन्दुत्तररूपं नादः संधानं संहिता सन्धिः सैषा गणेशविद्या गणनाय करिषिः निश्रग्गायत्री छन्दः गणपतिदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तेः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदम् हस्तैर्विद्धाणं मूषकध्वजं रक्तम् लम्ब शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं भक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय सहना वह नौन सह वीर कर्वावै तेजस्वीधीतमस्तुमा विद्विषा ओ शांति पतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं धृतं वच्मि सत्यं ्मि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धतात् अवोदरातात् सर्वतो मां पाणिपाणिसमन्तात् त्वं मां मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयं त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्नस् तिष्ठति सर्वं जगदिदं त्वयि सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं च पतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं धृतं वच्मि सत्यं वच्मि अवत्वं मा अववक्तार अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवा अवं पुरस्तात् अवोदरातात् अवो अवदक्षिणातात् अवचोर्धातात् अवोदरातात् सर्वतो मां पाणिपाणिसमन्तात् त्वं मां मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्व तो जायते सर्वं जगदिदं त्वत्प्रस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणप्रयातीतः अवस्था त्रयाधीतः त्वं देहत्रयाधीतः त्वं कालत्रयाधीतः त्वं धारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यानन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मा भूर्भुवः सुवरो गणादिम् पूर्वमुच्चार्य पर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धीं दुलसितं तारेण रुद्रम् एतत् त्वमनुस्वरूपम् पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तयरूपम् ुर् उत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणनायक ऋषिः निश्च ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तेः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रदं च वरदम् हस्तैर्विद्धाणं मूषकध्वजं रक्तम् शूर्पकर्णकं रक्तवाससं रक्तगन्धानुरिप्ताङ्गं रक्तपुष्पैः सुपूजितम् रक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्या तौ प्रकृतेः ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते कुलम्बोदरायै कदम्पाय विघ्ननाशिने शिवसुताय वर्णमूर्तये नमः सहनावत् सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तुमावित्तिषावहै ॐ शान्तिः शान्ति, शान्ति Gracias.

राम भी भवति सनातन हमारा युगेन्द्रराज वंशा मेरा कैसा शंकर शोभित भाने दा जय जय हो जय देव नेछु न मारा स्वामी धन्यदा आरती ओवाडू आरती ओवाडू जय देव जय देव जय धरा मनजण पेले रे राम जी औपीदा भवले एक बार

I'm be जय हो हा हा राम जय